अष्टम अध्याय अर्जुन उवाच किं तद्ब्रह्म किम् अध्यात्मं किं कर्म पुरुषोत्तमम् अधिभूतं च किं प्रोक्तम् अधिदैवं किम् उच्यते अधियज्ञो कथं कयत्र देहेऽस्मिन् मधुसूदनम् प्रयाणकाले च कथं तद्भिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभाववद्धतमुच्यते भूतो भवोद्भवो कारो विसर्गो कर्म संहितः अधिभूतं खरो भावः पुरुषो च अधिदैवतम् अधियज्ञोऽयम् एव यत्र देहे देहो भूतं वरो अन्तकाले च मम एव स्मरणं मुक्ता कलेवरं याति स मद्भावो याति नास्ति संशयः यं यं वायोऽपि स्मरणं भावं तज्जोति अन्त्यकलेवरं तं तं एव एति कन्तेयो तदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मम अनुस्मारयुज्ञ च मयि अर्पितो मनोबुद्धि मम एव यस्यसि असंशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थोऽनुचिन्तयन् कविमपुराणमनुशासितारम् अन्ननिहासम् अनुस्मरज सर्वस्य धातुरमचिन्तरूपम् आदित्यवर्णं तमसः परस्नां प्रयाणकाले मनसा चलेन भक्ता युक्तो जगबालेन चैवं बुभ्रो मध्ये प्रयाणयावेश्य शतम परं पुरुषं उपत्यै दिव्यं यदक्षरं वेदविद वदन्ति विश्यन्ति यतयो वितरागा यद् इच्छन्तो ब्रह्मचर्यं चारन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वदाराणि संयमः हृदि निरुद्ध च दुर्मुग्नि आधाय आत्मनः प्राणमस्थित जगदायाम् ओमिति अक्षरं ब्रह्म व्यवहारम् अनुस्मरं यः प्रयाति तज्जन्देहं स जाति परमं गतिम् अनन्यचेताः सततं या मां स्मरति निश्चितः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपत्ये पुनर्जन्म दुःखालयम् अशश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमं गता अब्रह्मभूतानं लोकः पुनर्विवर्तन अर्जुन मामुपेत्ता तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् आहो यद्ब्रह्मण विदुः रात्रिं योगो सहस्रान्तम् एते अहोरात्र विदो जनाः अव्यक्तनव्यक्तयो सर्वाः प्रभवन्ति अहोरागमे रात्रागमे प्रलीयन्ते तत्र एव अव्यक्तसंज्ञके भूतग्रामः स एव अयं भूत्वा भूत्वा प्रलीयते रात्रि आगमे अवश्यः पार्थो प्रभवति अहो आगमे परो तस्मात् भवन्ये अव्यक्तम् अव्यक्तं सनातनः यः स सर्वेषु भूतेषु नश्यतसु विनश्यति अव्यक्तमक्षर इति उक्त्वा तमो आहो परमं गतिं यं प्राप्य न निर्वितन्ते तद्धाम परमं मम पुरुषो स परः पार्थ भक्ता लभ्यत अनन्यास्य अनुष्ठानि भूतानि येन सर्वम् इदं ततम्
यत्र काले तु अनावृत्तिं आवृत्तिं च एव योगिनः प्रयातायन्ति तं कालं विवक्ष्यामि भरतर्षभ अग्निज्योतिः शुक्लः यश्नाशा उत्तरायणं यत्र प्रयाता गच्छन्ति ब्रह्मविद जनाः धूमरात्रि तथा कृष्ण यस्याशा दक्षिणायनं तत्र चन्द्रमासस्य योति योगी पाप निवर्तते शुक्ल कृष्णे गतिः एते जगतो शाश्वते मते एकया जाति अनावृत्तिम् अन्यया अवर्तते पुनः नायते सीति पार्थ ज्ञानं योगी मुच्यति कंचन तस्मात् सर्वकालेषु योगयुक्तो भव अर्जुन वेदेषु यज्ञेषु तपेषु चैव दानेषु जान्य पुण्यफलं पदिष्टम् अत्तेति तत् सर्वमिदं विदित्वा योगी परं स्थानम् उपैतम् इति परम तत्व लाभ विषयक अक्षर ब्रह्मजग नामक श्रीमद् भागवत अष्टम अध्याय भक्ति वेदांत तात्पर्य संपूर्ण।